नमस्ते ललिते देवि श्रीमत्सिंहासनेश्वरि भक्तानामिष्टदे मातः अभिरामि नमोऽस्तु ते चन्द्रोदयं कृतवती ताटङ्केन महेश्वरि आयुर्देहि जगन्मातः अभिरामि नमोऽस्तु ते सुधाघटे स श्रीकान्ते शरणागतवसले आरोग्यं देहि मे नित्यम् अभिरामि नमोऽस्तु ते कल्याणि मङ्गलं देहि जगन्मङ्गलकारिणी ऐश्वर्यं देहि मे नित्यम् अभिरामि नमोस्तु ते चन्द्रमण्डलमध्यस्ते महात्रिपुरसुन्दरी श्रीचक्रराजनिलये अभिरामि नमोऽस्तु ते राजीवलोचने पूर्णे पूर्णचन्द्रविधायिनि सौभाग्यं देहि मे नित्यम् अभिरामि नमोऽस्तु ते गणेशस्कन्दजननि वेदरूपे धनेश्वरी विद्यां च देहि मे कीर्तिम् अभिरामीनमोऽस्तु ते प्रिये मातः सौमाङ्गळ्यविवर्धिनी माङ्गल्यं देहि मे नित्यम् अभिरामिनमोऽस्तु ते मार्कण्डेयमहाभक्तसुब्रह्मण्यसुपूजिते श्रीराजराजेश्वरि त्वं ह्यभिरामि नमोऽस्तु ते सान्निध्यं कुरु कल्याणी मम पूजा गृहे शुभे बिम्बे दीपे तथा पुष्पे कुङ्कुमे मम अभिराम्या इदं स्तोत्रं यः पठे शक्तिसन्निधौ आयुर्बलं यशोवर्चो मङ्गलञ्च भवेत् सुखम् इति श्री अभिरामिभट्टार्कृतश्रीयभिरामि स्तोत्रम्